वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां समेषां स्वागतमस्ति। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बगोलायां व्याकरण विभागे सहायक आचार्य रूपेण कार्यं करोमि। अद्य भवतां कृते परिभाषेन्दुशेखरस्य चतुर्थपत्रे शब्दान्तरस्य प्राप्नुवन् विधि इत्यादि परिभाषा सप्तकम् अधिकृत्य अध्यापयिष्यामि। एताः सप्तपरिभाषाः भवन्ति। शब्दान्तरस्य प्राप्नुवन् विधिः अनित्यो भवति। शब्दान्तरस्य प्राप्नुवतः शब्दान्तरे प्राप्नुवतश्च अनित्यत्वम्। लक्षणान्तरेण प्राप्नुवन् विधिः अनित्यः। क्वचित् कृताकृत प्रसंगमात्रेणापि नित्यता। यस्य च लक्षणान्तरेण निमित्तं विहन्यते न तद् अनित्यम्। यस्य च लक्षणान्तरेण निमित्तं विहन्यते तदप्यनित्यम्। स्वरभिन्नस्य प्राप्नुवन् विधिः अनित्यो भवति इति सप्त परिभाषाः अत्र पाठ्यांशत्वेन वर्तन्ते। तत्र आदौ शब्दान्तरस्य प्राप्नुवन् विधिः अनित्यो भवति इति परिभाषावतरणं, पुनश्च तस्याः परिभाषायाः कृते प्रमाणम् उपन्यस्तमस्ति षदेशितः इति सूत्रभाष्ये सा स्पष्टा इति। ततः शब्दान्तरस्य प्राप्नुवतः शब्दान्तरे प्राप्नुवतश्च अनित्यत्वं, लक्षणान्तरेण प्राप्नुवन् विधिः अनित्यः। तद्विषये कैयटेन असिद्धवदत्राभात् इति सूत्रभाष्ये उपन्यस्तम्। एवमेव क्वचित् कृताकृत प्रसंगमात्रेणापि नित्यता। यस्य च लक्षणान्तरेण निमित्तं विहन्यते न तद् अनित्यम्। यस्य च लक्षणान्तरेण निमित्तं विहन्यते तदप्यनित्यम्। स्वरभिन्नस्य प्राप्नुवन् विधिः अनित्यो भवति। तत्र इयं परिभाषा लुटः प्रथमस्य डारौरसः इति सूत्रभाष्ये पठिता। एवञ्च एताः सप्त परिभाषाः अधिकृत्य अद्यतनपाठः भविष्यति। तत्र पाठस्य आरम्भं कुर्मः। अधुना भवतां बाधबीज प्रकरणस्थ परिभाषाणां पाठः प्रचलति। अस्मिन् प्रकरणे याः परिभाषाः वर्तन्ते ताः सर्वा अपि शास्त्राणां परस्परं बाध्यबाधकभावं निरूपयन्ति इति एतत् सर्वमस्य प्रकरणस्य आरम्भात् ज्ञायते भवद्भिः। तत्र पूर्वपरयोः शास्त्रयोः न केवलं परत्वमेव प्रयोजकं पूर्वशास्त्रस्य बाधे, अपितु क्वचित् परमपि शास्त्रं पूर्वशास्त्रं बाधते यदि तच्छास्त्रं नित्यम् अंतरंगम अपवादः स्यात् इत्ययमंशः पूर्वपर नित्यांतरंगापवादानाम् उत्तरोत्तरं बलीयः इति परिभाषयैव लब्धः आसीत्। अनया रीत्या बाध्यबाधक भाव निरूपिकाः काश्चन परिभाषाः अधीयमानाः वर्तन्ते भवद्भिः अस्मिन् प्रकरणे आरम्भादेव। तस्मिन् क्रमे पूर्वस्मिन् पाठे एतत् स्मरन्तु, विकरणेभ्यो नियमो बलीयान् परान्नित्यं बलवत् इति द्वे परिभाषे भवद्भिः पठिते अध्यापिते च अस्माभिः। तयोः परान्नित्यं बलवत् इति परिभाषायां कृताकृत प्रसंगी नित्यं तद्विपरीतम् अनित्यम् इति निरूपितम् आसीत्। सोदाहरणम्। कृते अकृते च यत् शास्त्रं प्रवर्तते तन्नित्यम् इति तदर्थः। तत्र प्रथमांशः भवति नित्यत्वांशः, द्वितीयस्तु अनित्यत्वांशः। तयोः नित्यत्वांश विषयक निरूपणं सोदाहरणं तस्यां परिभाषायां विहितमासीत्। अधुना पाठेऽस्मिन् अनित्यत्वांशमधिकृत्य याः सप्त परिभाषाः
ग्रंथकारेण व्याख्याताः ताः अध्याप्यन्ते क्रमेण। एतासु सर्वास्वपि केन हेतुना अनित्यता भवति इति निरूपयिष्यते। एताः सप्तपरिभाषाः शब्दान्तरस्य प्राप्नोन् विधिः अनित्यो भवति इत्यादि रीत्या पाठ्यांशतत्वेन पूर्वमेव उक्तं। पुनः स्मरन्तु क्रमं। शब्दान्तरस्य प्राप्नुवन् विधिः अनित्यो भवति इति प्रथमा, शब्दान्तरस्य प्राप्नुवतः शब्दान्तरे प्राप्नुवतश्च अनित्यत्वं द्वितीया, लक्षणान्तरेण प्राप्नुवन् विधिः अनित्यः इति तृतीया, क्वचित् कृताकृत प्रसंगमात्रेणापि नित्यता इति चतुर्थी परिभाषा, यस्य च लक्षणान्तरेण निमित्तं विहन्यते न तत् अनित्यम् इति पंचमी, यस्य च लक्षणान्तरेण निमित्तं विहन्यते तदप्यनित्यमिति षष्ठी परिभाषा, स्वरभिन्नस्य प्राप्नुवन् विधिः अनित्यो भवति इति सप्तमी परिभाषा। अनया रीत्या एताः सप्त अत्र मुख्यतया मुख्यांशत्वेन अध्याप्यन्ते। एतासु क्वचित् कृताकृतक प्रसंगमात्रेणापि नित्यता इति परिभाषायां नित्यत्वांश एव व्याख्यायते। तथापि तद्विपरीतं सर्वम् अनित्यम् इत्यत्रैव तात्पर्यं तस्याः अपि। तत्सर्वम् अस्मिन् पाठे क्रमेण सावतरणं सर्वाः परिभाषाः सोदाहरणं प्रस्तूयन्ते भवतां पुरतः। इत्थं पाठे अस्मिन् प्रतिपाद्यमानासु प्रथमा शब्दान्तरस्य प्राप्नुवन् विधिः अनित्यो भवति। अस्याः परिभाषायाः अवतारिका भवतां पुरतः उपस्थाप्यते। तेन भवद्भिः ज्ञातुं शक्यते किमर्थम् इयं परिभाषा अङ्गीकृता। तत्र परान्नित्यं बलवत् इति परिभाषायां कृताकृत प्रसंगी नित्यं तद्विपरीतम् अनित्यम् इति उक्तम्। तत्र पूर्वांशस्तु सोदाहरणं व्याख्यातः तुदति इत्यादौ परादपि गुणात् नित्यत्वात् शप्रत्ययादिर्भवति इति कथनेन। अधुना नित्यानित्यलक्षणे द्वितीयांशः यः भवति अनित्यत्वांशः, तस्य अनित्यत्वांशस्य प्रसंगात् व्याख्यानं क्रियते। तत्र उक्तं पूर्वमेव कृताकृत प्रसंगी नित्यं तत् कीदृशम् इत्युक्ते अवतारिकायां स्पष्टं लिखति ग्रंथकारः, यद्व्यक्ति संबंधितया यस्य विधेः पूर्वं प्रवृत्तिः तद्व्यक्ति संबंधितया पुनः स एव विधिः प्राप्नोति चेत् सः नित्यः। यदा तु स एव विधिः भिन्न व्यक्ति संबंधितया प्राप्नुयात् तर्हि सः अनित्यः। अस्य अयमाशयः कथनस्य एकस्मिन्नेव लक्ष्ये यदि कार्यद्वयं युगपत् प्राप्नुतः ते उभे अपि नित्ये स्याताम्। तयोः यत्कार्यं कृते अकृते च समान शब्दस्य प्राप्नोति तर्हि तन्नित्यम्। यत्तु कार्यं कृते अन्यस्य प्राप्नोति अकृते तु अपरस्य प्राप्नोति तर्हि तदनित्यम् इत्यमुमाशयं प्रकटयति इयं परिभाषा शब्दान्तरस्य प्राप्नुवन् विधिः अनित्यो भवति। अस्याः परिभाषायाः अर्थः यो विधिः पूर्वं यच्छब्द संबंधितया, तत्र यद्व्यक्ति संबंधितया इत्युक्तमासीत् अवतारिकायां, तस्यैव विवरणं। यो विधिः पूर्वं यच्छब्द संबंधितया प्राप्तः अनन्तरं तु शब्दान्तरस्य प्राप्नोति तर्हि सः अनित्यः इत्यर्थः। अत्र उदाहरणं भवति मुमुदे। उदाहरणेन इतोपि स्पष्टं भविष्यति। मुदहर्षे इति धातोः परोक्षे लिट् इति सूत्रेण लिट् लकारे आत्मनेपदे प्रथमपुरुष एकवचन विवक्षायां तिप्तज्झि इत्यादिना सूत्रेण तप्रत्यये मुद् त इति जाते
असंयोगाल्लिट कित् इति सूत्रेण असंयोगात् परस्य अपिल्लिटः कित्वे लिट् च इति सूत्रेण आर्धधातुकत्वे लिटिधातोरनभ्यासस्य इति सूत्रेण द्वित्वे कृते मुद् मुद् त इति जाते पूर्वोऽभ्यासः इति सूत्रेण पूर्वस्य अभ्यास संज्ञायां हलादिशेषः इति सूत्रेण अभ्यास दकारस्य लोपे मु मुद् त इति जाते पुगंत लघुपदस्य च इति सूत्रेण मुद् शब्दस्य उकारस्य लघुपद गुणे प्राप्ते किंगिति च इति सूत्रेण गुणनिषेधे लिटस्तझयोरेशिरेच् इति सूत्रेण तकारस्य एषादेशे शित्वात् सर्वादेशः सः एवञ्च तप्रत्ययस्य एषादेशे मु मुद् ए इति मिलित्वा मुमुदे इति सिद्ध्यति। अत्र मुद् त इत्यवस्थायां लिट् च इति लिटः आर्धधातुकत्वात् तत्परे पुगन्तलघुपदगुणः प्राप्तः तत्सममेव असंयोगाल्लिट् कित् इति कित्वं च प्राप्तम्। तत्र गुणे कृते यद्व्यक्ति संबंधितया कित्वं प्राप्नोति तदकृतेपि तद्व्यक्ति संबंधितयैव कित्वं प्राप्नोति। अतः कित्वं कृताकृत प्रसंगित्वात् नित्यम्। तद्विपरीततया गुणस्तु अभ्यासात् पूर्वं धातोः उकारस्य प्राप्तः द्वित्वानन्तरं तु द्वितीय मुद शब्द उकारस्य, अतः सः भिन्न शब्दस्य प्राप्नोति। अतः शब्दान्तरात् प्राप्तः इति कारणात् तस्य अनित्यत्वात् अनित्यत्वं प्रकल्प्य समान शब्द प्रवृत्त्यर्हताम् आश्रित्य कित्वस्य नित्यत्वात् तदेव पूर्वं भवति इति स्थितिः। अस्याः परिभाषायाः अंगीकारे अन्यत्रापि फलं वक्तव्यं किल, तत्फलमधुना निरूप्यते। एषि शिशति इति परिभाषायाः अस्याः फलं भवति। इषधातोः धातोः कर्मणः समानकर्तृकादिच्छायां वा इति सूत्रेण सन् प्रत्यये अनुबन्धलोपे इषु स इति जाते आर्धधातुकं शेषः इति आर्धधातुकसंज्ञायां पुगन्तलघुपदस्य च इति लघुपदगुणे एषु स इति जाते आर्धधातुकस्येड्वलादेः इति इडागमे एषु इस् इति जाते संयंगोः इति द्वितीय एकाचः शिस् इत्यस्य द्वित्वे एषिस् शिस् इति जाते पूर्वोऽभ्यासः इति अभ्यास संज्ञायां हलादिशेषः इति सकार लोपे एषि शिष् एषि शिस इत्यस्य सनाद्यन्ता धातवः इति सूत्रेण धातु संज्ञायां लटि तिपि शपि एषि शिस अ ति इति जाते अतो गुणे इति पररूपे आदेश प्रत्यययोः इति सनः सस्य प्रत्ययावयवत्वात् शत्वे एषि शिशति इति सिद्ध्यति। परिभाषानुगुणम् अपेक्षितः विषयः अपेक्षितः अंशः कः अस्माकम् अत्र इत्युक्तौ ईश स इत्यवस्थायां द्वित्वम् इड्विधिश्च युगपत् प्राप्नुतः। तत्र इड्विधिस्तु द्वित्वे कृते अकृते सनः एव भवति। द्वित्वं तु इड्विदेः पूर्वं प्रवृत्तं तर्हि द्वितीय एकाचः सनः सकारस्य भवति। द्वित्वे कृते तु शिस् शब्दस्य भवति। अतः कृते अकृते च समान शब्दस्य प्राप्तत्वात् इड्विधिः पूर्वं भवति नित्यत्वात् तेन एषि शिशति इति सिद्ध्यति। इयं परिभाषा शदेः शितः इति सूत्रे भाष्ये स्पष्टा। तद्भाष्यविचारम् अधुना प्रसंगात् प्रस्तूयते। तत्र शदेः शितः इति सूत्रभाष्ये न्यविशत इत्यत्र विकरणे कृते तदन्तस्य
अट् कृते अट् अकृते धातुमात्रस्य इति अट् अनित्यः इत्युक्तम्। न्यविशत व्यक्रीणित इत्यादौ अडागमे तेन व्यवधानात् नेर्विषः इत्यादि प्रकरणस्य प्राप्तिर्न स्यात् इति तदर्थम् उपसर्ग पूर्व नियमे अड्व्यवाये उपसंख्यानम् इति वार्तिकम् आरब्धं तस्मिन् भाष्ये। न्यविशत व्यक्रीणित इति उदाहरणेषु नेर्विषः इत्यादि प्रकरणस्य प्राप्तिः न स्यात् इति तदर्थम् उपसर्ग पूर्व नियमे अड्व्यवाये उपसंख्यानम् इति वार्तिकम् आरभ्यते। तद्व्याख्यावसरे अयं विचारः प्रस्तुतः। ननु चायमड् धातुभक्तो धातुग्रहणेन गृहीष्यते न सिद्ध्यति अंगस्य हि अडुच्यते विकरणान्तञ्च अंगं सोऽसौ संघातभक्तः न शक्यो धातुग्रहणेन गृहीतुम्। एवं तर्हि इदमिह संप्रदार्यम् अट्क्रियतां विकरण इति किमत्र कर्तव्यं परत्वात् अडागमः नित्याः विकरणाः कृते अटि प्राप्नुवन्ति अकृतेऽपि। ततः अडपि नित्यः कृतेष्वपि विकरणेषु प्राप्नोति अकृतेष्वपि प्राप्नोति इत्युक्त्वा अनित्यो अट् अन्यस्य कृतेषु विकरणेषु प्राप्नोति अन्यस्य कृतेषु शब्दान्तरस्य च प्राप्नुवन् विधिः अनित्यो भवति इत्युक्तं भाष्यकृता तत्र भाष्ये। एवञ्च विकरणे कृते तदन्तस्य अडागमः अकृते तु केवल धातोः इति अयमड् अनित्यः इति तस्य भाष्यस्य आशयः। अनेन अडागमस्य भिन्न भिन्न शब्दस्य प्राप्तत्वात् तस्याप्यनित्यत्वात् तत् आदौ प्रवर्तते। अनेन भाष्येण परिभाषा सत्वे प्रमाणमपि प्रदर्शितम्। नाम शब्दान्तरस्य च प्राप्नुवन् विधिः अनित्यो भवति इति परिभाषा सत्वे इदमेव भाष्यं प्रमाणं। यतः इयं परिभाषा न्यविशत व्यक्रीणित इति एतादृश उदाहरणं स्वीकृत्य तत्र सञ्चारिता। एवञ्च नित्यानित्य स्वरूपं कीदृशं ग्राह्यम् इत्यपि अत्र परिभाषया निरूपितमस्ति। अधुना अग्रिमा परिभाषा भवति शब्दान्तरस्य प्राप्नुवतः शब्दान्तरे प्राप्नुवतश्च अनित्यत्वम्। तद्विषये उपस्थापनं कुर्मः। एतावता शब्दान्तरस्य प्राप्नुवन् विधिः अनित्यः इति परिभाषा तु समाप्ता। तत्र यथा उद्देश्यभेदे न नित्यत्वं तथा निमित्तभेदेपि न नित्यत्वम् इति निरूपयितुम् इयं परिभाषा पठ्यते। शब्दान्तरस्य प्राप्नुवतः शब्दान्तरे प्राप्नुवतिश्च अनित्यत्वम् इति। उद्देश्यभेदेन कस्याः परिभाषायाः अर्थः भवति उद्देश्यभेदेन यथा कश्चन विधिः अनित्यः इत्युच्यते निमित्तभेदेपि सः अनित्य एव भवति। निमित्तशब्देन अत्र पञ्चम्यन्तं सप्तम्यन्तं च स्वीक्रियते। अतएव परिभाषायां शब्दान्तरात् शब्दान्तरे एते द्वे पदे वर्तेते। अनेन परिभाषायाः अर्थः एवं फलति यो विधिः पूर्वं यच्छब्दात् परत्वनिमित्तेन प्राप्नोति स एव अनन्तरं शब्दान्तरात् परत्वमाश्रित्य प्राप्नुयात् तर्हि सः अनित्यः। एवमेव यो विधिः पूर्वं यच्छब्दनिमित्ते परे प्राप्तः स एव यदि अनन्तरं यदि शब्दान्तरे परे प्राप्नोति तर्हि सोऽपि अनित्यः इति। अधुना अस्याः परिभाषायाः अङ्गीकारे फलम् उच्यते। शब्दान्तरात् शब्दान्तरे इति पदद्वयं तत्र उक्तं। तस्मात् पञ्चम्यन्तं सप्तम्यन्तं च तत्र निमित्तम् इत्यपि उक्तमेव। तत्र आदौ शब्दान्तरात् इत्यस्य फलं पश्यामः। तत्र उदाहरणं भवति अजरांसि इति। अविद्यमाना जरा यस्य कुलस्य इत्यर्थे नयोस्त्यर्थानां बहुव्रीहिर्वाच्यो वाचोत्तरपदलोपश्च इति वार्तिकेन समासे समस्तात् अजर शब्दात् नपुंसकलिंगे प्रथमा बहुवचने जसि
परत्वात् पूर्वं जराया जरश्च इति सूत्रेण जरसादेशे अजरस् जस् इति जाते जश्शोः शि इति सूत्रेण जसः स्यादेशे शि सर्वनाम स्थानम इति सर्वनाम स्थान संज्ञायाम् अजरस्सु इ इति जाते नपुंसकस्य झलचः इति नुमागमे अजरंसु इ इति स्थिते शान्तमहत संयोगस्य इति सूत्रेण दीर्घे अजरांसि इति सिद्ध्यति। अत्र अजरस्सु अस् इति स्थिते नित्यत्वात् स्यादेशे नुंजरसोः प्राप्तयोः नित्यत्वाद् नुमि निर्दिश्यमानस्य व्यवधानात् जरसादेशो न स्यात्। पूर्वं जसः स्थाने शीः अजर शब्दात् प्राप्तः आसीत्, जरसादेशे तु अजर शब्दात्, अतः पूर्वं शीः न क्रियते, जरस एव क्रियते। एवंच शब्दान्तरात् प्राप्नुवतः अनित्यत्वे परत्वात् जरसि इति इष्टं सिद्ध्यति। अधुना शब्दान्तरे इत्यस्य फलम् उच्यते। तत्र सप्तम्यन्त निमित्तमाश्रित्य इत्यस्य फलं बिभिद्वान् इति। भिद् धातोः लिटि लिटः क्वसुश्च इत्यनेन क्वसु प्रत्यये अनुबन्धलोपे भिद् वस् इति स्थिते लिटि धातोरनभ्यासस्य इति द्वित्वे अभ्यास संज्ञायां हलादिशेषः इति लोपे अभ्यासे चर्च इति भस्य जष्ट्वेन बकारे बिभिद् वस् इत्यस्मात् प्रातिपदिकत्वे सौ नाम सुप्रत्यये उगिदचां सर्वनाम स्थाने धातोः इति नुमागमे सर्वनाम स्थाने च संबुद्धौ इति उपधा दीर्घे सस्य लोपे बिभिद्वान् इति सिद्ध्यति। अत्र हि भिद् वस् इत्यवस्थायां लिटि धातोः इति द्वित्वं वस्वेकाजाद् घसाम् इति इडागमश्च प्राप्नोति। द्वित्वानन्तरं शब्दान्तरात् प्राप्तत्वात् इड् अनित्यः, तथैव पूर्वम् इडागमे कृते तु द्वित्वस्य इव शब्दान्तरे परे प्राप्तत्वात् द्वित्वोऽपि अनित्य एव। एवं स्थिते उभयोः अनित्यतायां समानायां परत्वाद् इडागमः प्राप्नोति। तद्वारणाय कृते द्वित्वे य एकाच् तस् इति तत्र अर्थः कल्पितः। एतत् सर्वं वस्वेकाजाद् घसाम् इति सूत्रे भाष्ये स्पष्टम्। अनेन भाष्य प्रमाणेन सिद्धमिदं शब्दान्तरे प्राप्नुवतश्चापि अनित्यत्वम् इति। अधुना इत्येतावता पूर्वोक्ते ये द्वे परिभाषे व्याख्याते तयोः मूलकमेव परिभाषान्तरं पठ्यते। लक्षणान्तरेण प्राप्नुवन् विधिः अनित्यः इति। अस्याः परिभाषायाः अर्थः भवति पूर्वपरिभाषायां यद्व्यक्तिसम्बन्धितया इत्याद्यवतारिकायां व्यक्तिशब्दः शास्त्रपरकम्, अतः तदेव मनसि निधाय इयं परिभाषा पठिता वर्तते। लक्षणान्तरेण, लक्षणं नाम शास्त्रम् अथवा सूत्रम् इति। एवञ्च अर्थः सम्पूर्णः एवं फलति। यो विधिः पूर्वं येन लक्षणेन प्राप्तः अनन्तरं तु लक्षणान्तरेण प्राप्नोति तर्हि सोऽपि विधिः अनित्यो भवति। अतिदेश विषये इयम् असिद्धवत् इति सूत्रे कैयटेन उक्ता। तत्र असिद्धवत् अत्राभात् इति सूत्रे भाष्ये परिभाषा विषये कैयटेन कथं निरूपितमिति प्रतिपादयामि। असिद्धवदत्राभात् इति सूत्रे भाष्ये असिद्धवत् इति सूत्रस्य अभावे कुर्वः, कुर्मः, कुर्यात् इति उकारलोपे कृते सार्वधातुक परः उकारः इति उत्पन्न न प्राप्नोति इति दोषः उक्तः। तत्र आदौ प्रक्रियां जानन्तु। कुर्वः इत्यत्र एकत्र कृधातोः लटि वस्प्रत्यये शपि प्राप्ते तनादिकृञभ्य उः इति उप्रत्यये कृ उ वस् उकारस्य आर्धधातुक संज्ञा
ततः धातोः ऋकारस्य सार्वधातुकार्धधातुकयोः इत्यनेन गुणे रपरत्वे कर् उ वस् इति स्थिते उकारस्य गुणः वसः अपित् सार्वधातुकत्वात् ञत्वातिदेशात् न भवति। अत उत्सार्वधातुके इति ककारोत्तरवर्त्यकारस्य उकारे कुर् उ वस् इति स्थिते नित्यं करोतेः इति उकार प्रत्ययस्य लोपे सस्य ऋत्वे विसर्गे कुर्वः इति सिद्ध्यति। एवञ्च भाष्य असिद्धवद् इति सूत्रभाष्ये असिद्धवदिति सूत्रस्य अभावे कुर्मः कुर्वः कुर्यादिति न स्यादिति यदुक्तं तद्व्याख्याने कैयटः एवम् आरब्धवान्। ननु च सार्वधातुकपर उकारः इत्याश्रीयमाणे नित्यत्वात् कृतेप्युकारे तल्लोपस्य स्थानिवद्वात् उत्वं न भविष्यति। अत्र हि परत्वात् गुणे कृते उकारलोपः ततश्च अनादिष्टादचः पूर्वस्य विधौ अस्त्येव स्थानिवद्भावः प्रत्ययलक्षणं तु वर्णाश्रयत्वात् मा भूत्। वर्णाश्रये नास्ति प्रत्ययलक्षणम् इति काचित् परिभाषा वर्तते, तस्मात् प्रत्ययलक्षणं तु अत्र भवितुं नार्हति वर्णाश्रयत्वात्। एवं तर्हि परिहारान्तरस्य वक्ष्यमाणत्वात् स्थानिवत्वं तु भाष्यकृता नाश्रितम्, अथवा नित्यत्वात् पूर्वम् उकारलोपः पश्चात् गुणः कृते हि उकारलोपे प्रत्ययलक्षणमिति गुणेन भाव्यं, ततः लक्षणान्तरेण च प्राप्नुवन् विधिः अनित्यः इति गुणस्य अनित्यत्वं, ततश्च अनादिष्टादचः पूर्वोकारः इति तद्विधौ नास्ति स्थानिवद्भाव इति प्रकृतपरिभाषायाः प्रस्तावं कृतवान् कैयटः। तेन इयमपि परिभाषा कैयटमते व्याख्याता तत्र नागेशभट्टेन ग्रन्थकारेण परिभाषेन्दुशेखरकर्ता नागेशभट्टः तेन एतद्विषये उद्योते किमपि नोक्तम्। अतः असिद्धवदिति सूत्रे कैयटः इति कथनात् तत्र अरुचिरपि प्रदर्शिता तेन। अधुना एतावता यज्जातं तत्र नित्यानित्यविचारे शास्त्राश्रयणं व्यक्त्याश्रयणं वा कृत्वा परिभाषाः उपस्थापिताः। यदा केवलं शास्त्रेण विधीयमान कार्ययोरेव प्रसंगः तदा तु कृताकृत प्रसंग मात्रेणापि नित्यता स्वीक्रियते। एतन् मनसि निधाय परिभाषान्तरं पठति। क्वचित् कृताकृत प्रसंग मात्रेणापि नित्यता, परिभाषार्थस्तु स्पष्ट एव कृताकृत प्रसंग मात्रेण नित्यता स्वीक्रियते। तदा शास्त्राश्रयणं व्यक्त्याश्रयणं वा कृत्वा नित्यानित्य विचारो नैव क्रियते इति भावः। तुदति इत्यादौ तुदधातोः लटि तिपि शपि तत्र शपि प्राप्ते तद्बाधित्वा तुदादिभ्यः शः इति शविकरणं प्राप्तं, तदैव लघुपदगुणश्च प्राप्तः। गुणे कृते अकृते च शः प्राप्नोति, शे कृते तु तस्य अपित् सार्वधातुकत्वात् ञत्वादिदेशात् गुणो न भवति इति स्थितिः। ततः कृताकृत प्रसंग मात्र चिन्तया गुणं बाधित्वा शः क्रियते, विकरण प्रत्यय शः क्रियते, तेन तुदति इत्यादि सिद्ध्यति इति वस्तुस्थितिः। यद्यत्र पूर्वोक्त परिभाषानुसारेण गुणे कृते विकरणस्य तोदिति शब्दान्तरात् स्थानिवत्वेन धातुत्वादि देशे तु लक्षणान्तरात् प्राप्तत्वेन अकृते तु तुदित्यस्मात् प्राप्तत्वेन विकरणं शः अनित्य एव स्यात्। तथा सति पूर्वं गुणे कृते तोदति इति अनिष्टं रूपं सिद्ध्यति। तस्मात् लक्ष्यानुसारेण शास्त्राश्रयणतया व्यक्त्याश्रयणतया वा नित्यानित्य विचारम् अकृत्वा कृताकृत प्रसंग मात्रेण नित्यानित्य विचारः अत्र क्रियते। तस्य फलं तुदति इत्यादौ तत्र लक्षणान्तरात् प्राप्नोति वा शब्दान्तरात् प्राप्नोति वा इति एतत् सर्वम् अविचिन्त्य केवलं कृताकृत प्रसंग मात्रं स्वीकृत्य
परत्वात् तत्र नित्यत्वात् शः एव भवति, गुणस्तु परोपि न भवति इति निरूपितम्। अनया रीत्या क्वचित् कृताकृत मात्रेणापि अनित्यता इति परिभाषायाः विचारः समाप्तः। अधुना यस्य च लक्षणान्तरेण निमित्तं विहन्यते न तत् अनित्यम् इति परिभाषा विचार्यते। पूर्वोक्त परिभाषा रीत्या कृते द्वितीये नित्यत्वेन अभिमतस्य कार्यस्य लक्षणविशेषं व्यक्तिविशेषं च अनपेक्ष्य पुनः प्रसंगमात्रं नित्यत्व व्यवहारे प्रयोजकं न तु बाधकाबाधित फलोपहित प्रसंगोपि नित्यत्व व्यवहारे प्रयोजकः। अनया रीत्या नित्यत्व व्यवहाराय बाधकेन अबाधितः फलोपदायकत्वमपि स्यादिति अनपेक्षितम्। उदाहरणेन स्पष्टं भवति, लौकिक उदाहरणेन यथा कुलालहस्ते यः दण्डः तस्य घटं प्रति कारणत्वे सति घटरूपफलजनकत्वेन फलोपदायकत्वम् अस्ति, परन्तु अरण्यस्थदण्डस्य कुलालरूपकारणान्तरसंयोगाभावात् घटरूपफलजनकत्वाभावे फलोपदायकत्वं नास्ति चेदपि तस्य दण्डं प्रति कारणता तु अक्षता एव। फलोपदायकत्वाभावात् तस्य फलजनकता विहन्यते, तावतापि कारणता अभावस्तु तत्र न क्रियते, नैव तथा आश्रीयते इत्यर्थः। तेन प्रसंगमात्रेण नित्यतां प्रदर्श्य तदर्थिकां परिभाषां पठति ग्रन्थकारः। यस्य च लक्षणान्तरेण निमित्तं विहन्यते न तत् अनित्यम्। अरण्यस्थ दण्ड दृष्टान्तवत् यदि लक्षणान्तरेण कस्यचित् सूत्रस्य निमित्तं विहन्यते तावता तस्य नित्यत्वहानिस्तु न भवति, ततः तन्नित्यमेव भवति इत्यर्थः। अस्याः परिभाषायाः फलं कथ्यते आह्वः प्रह्वः इति। इत्यादि स्थलेषु आङ्पूर्वकात् ह्वेय स्पर्धायाम् इति धातोः आदे च उपदेशे अशिति इति सूत्रेण आत्वे आतश्चोपसर्गे इति कप्रत्यये प्राप्ते कविधौ सर्वत्र संप्रसारणिभ्यो डः इति वार्तिकेन डप्रत्यये डित्वसामर्थ्यात् अभस्यापि टेर् लोपे विभक्तिकार्ये आह्वः इत्यादि सिद्धिः। यदि अत्रापि कप्रत्ययः स्यात् तर्हि कित्वात् तस्मिन् परे धातोः संप्रसारणं प्राप्नोति आकारलोपश्च। तत्र नित्यत्वात् आकारलोपं बाधित्वा पूर्वं संप्रसारणे कृते पूर्वरूपे उवङि च आहुवः प्रहुवः इत्याद्यनिष्टम् आवद्येत। अतः कप्रत्यय स्थाने डः विहितः वार्तिककारेण। तत्र भाष्यकारेण प्रकृत उदाहरण प्रसंगे कप्रत्ययेणापि आह्वः इति सिद्ध्यति इत्युक्तम्। यथात्र संप्रसारणं नित्यं तथैव संप्रसारणे कृते अकृते च आकारलोपोऽपि नित्य एव। तत् कथम् इत्युक्ते तत्र आह्वा अ इति दशायां पूर्वं संप्रसारणे आहु आ अ इति स्थिते अत्र अंतरंगेण पूर्वरूपेण बाध्याकारस्य लोपः अनित्यः न, यतः तस्य निमित्तं लक्षणान्तरेण नष्टः, अतः सोऽपि न अनित्यः अपितु नित्य एव। अतः कृताकृत प्रसंगमात्रेण लोपोऽपि नित्यः भवति। एवं सति संप्रसारण लोपयोः तुल्यत्वात् परत्वात् आकारलोपे ततः संप्रसारणे यणादेशे च आह्वः इति सिद्ध्यति इति तत्र भाष्यकारेण समाहितम्। एवञ्च आकारलोपोत्तरम् उवङ् तु न भवति इति उवंशङ्का तु तत्र न कार्या। कुतः इत्युक्ते आकारलोपस्य आभियत्वात् तत्र व्यवधानमस्ति,
तस्मात् आकारलोपोत्तरम् उवङ् न भवति आफः इति सिद्ध्यति। किमर्थमयं प्रसङ्गः अत्र आनीतः इत्युक्तौ इयं परिभाषा भाष्यसम्मता इति प्रमाणयितुम् अयं प्रसङ्गः आनीतः। वस्तुतस्तु तत्र डप्रत्ययेनैव निर्वाहः कर्तव्यः इत्येतत् सर्वं कौमुद्यामपि स्पष्टमस्ति कृदन्तप्रकरणे। अनेन अस्याः परिभाषायाः विषयस्तु समाप्तः। अधुना पूर्वपरिभाषायां बाधकाबाधित फलोपहितत्वांशः प्रसंग इत्यस्य न विशेषणीकृतः। तेन बाधकाबाधित स्थितौ प्रसंगमात्रेण नित्यत्वस्य वर्णनं कृतम्। अधुना बाधकाबाधित फलोपहितांशं प्रसंग इत्यस्य विशेषणीकृत्य परिभाषा पठ्यते। यस्य च लक्षणान्तरेण निमित्तं विहन्यते तदप्यनित्यम्। परिभाषार्थः एवं यस्य सूत्रस्य निमित्तं लक्षणान्तरेण विहन्यते तच्छास्त्रमपि अनित्यं भवति। एतत् सर्वं तु लक्ष्यानुरोधात् ज्ञातव्यम्। स्वमोर्नपुंसकादिति सूत्रे भाष्ये इयं प्रसंगोपन्यस्ता। तत्र स्वमोर्नपुंसकादिति सूत्रे भाष्ये तच्छब्दात् नपुंसकलिंगे सौ तद् सु इति दशायां त्यदादीनामत्वं क्रियेत उत स्वमोरिति लुग् इति प्रसंगे भाष्ये विचारः कृतः। अत्वे कृते अकृते लुकं नित्यमिति मत्वा भाष्यकृता अनित्यो लुग् इति इत्युक्तम्। तद्व्याख्याने कैयटः यस्य च लक्षणान्तरेण निमित्तं विहन्यते न तत् अनित्यम् इत्येतत्तु पाक्षिकम्। यद्वा द्वयोः लक्षणयोः संप्रधारणं क्रियते तदा यल्लक्षण प्रवृत्तावपि यस्य द्वितीयस्य लक्षणस्य प्रवृत्ति विघातो नास्ति तत्प्रति न तस्य दौर्बल्यम्। लक्षणान्तरेणैव एतत् प्रवृत्ति निवारणात् इत्युक्तम्। ततः लौकिकं दृष्टान्तमपि प्रदर्शयति। यथा बालिसुग्रीवयोः युध्यमानयोः भगवता रामेण बालिनी हतेपि सुग्रीवस्य बालितः प्राबल्यं न व्यवहरन्ति जनाः। सर्वे जानन्ति यद्यपि रामेण बाणेन हतः बाली, तस्मात् सुग्रीवस्य तत्र बाल्यपेक्षया प्राबल्यं नैव स्वीक्रियते। एवमेव भगवत्सहायैः पाण्डवैः जये लब्धेपि पाण्डवानां प्राबल्यं व्यवहरन्ति जनाः। यद्यपि तत्र श्रीकृष्णेन साहाय्यम् आचरितं तस्मादेव पाण्डवानां जयः आसीत्, तथापि पाण्डवानामेव प्राबल्यं व्यवहरन्ति जनाः इति कैयटः प्रदीपे भाष्यव्याख्याने उक्तवान्। तेन किं सिद्धं, कस्य प्राबल्यं कस्य अप्राबल्यम् इत्यादिकं सर्वं लक्ष्यानुरोधात् स्वीक्रियते। अनेन सर्वमिदं लक्ष्यानुरोधात् व्यवस्थितम् इति आयातम्। अधुना नित्यानित्य प्रसंगात् लुटः प्रथमस्य डारौ रसः इति सूत्रे भाष्ये पठिताम् अपरां परिभाषाम् अवतार्य ग्रंथकारः व्याख्याति। सा च परिभाषा स्वरभिन्नस्य प्राप्नोन् विधिः अनित्यो भवति। तत्र परिभाषार्थः एवं स्वरभिन्नस्य नाम उदात्तादिस्वरेण भिन्नस्य प्राप्नुवन् विधिः अनित्यः भवति। किमत्र उदाहरणं, दध्युदकम्। दध्युदकम् इति उदाहरणं। तत्र दधि उदकम् इति स्थिते न विषयस्य अनिसन्तस्य इति फिट् सूत्रं वर्तते द्वितीयपादे। तेन सूत्रेण दधि शब्दस्य आद्युदात्तस्वरः क्रियते तदा अनुदात्तं पदमेकवर्जम् इति सूत्रेण अनुदात्त इकारस्य स्थाने यण् प्राप्नोति। यदि उदके केवले इति सूत्रेण दधि शब्दस्य अन्तोदात्तः क्रियेत तदा उदात्त इकारस्य यण् प्राप्नोति। इत्थम् अत्र प्रसज्यमानः यण् स्वरभिन्न शब्दरूपस्य प्राप्तत्वात् अनित्यः। अतः उदके केवले इति सूत्रस्य पूर्वप्रवृत्तौ
अन्तोदात्तस्य इकारस्य यण् भवति तेन उदात्त स्वरितयोर्यणः स्वरितोऽनुदात्तस्य इति सूत्रेण उदकशब्दस्य उकारः स्वरितः क्रियते। अनेन उदाहरणेन इदं ज्ञातं यत् स्वरभिन्नस्य प्राप्नुवन् विधिरपि अनित्यः इति। तत्र ग्रन्थे एवं उद्धरति ग्रन्थकारः, यत्र तु एकस्यैव कार्यस्य परत्वं नित्यत्वं च तत्र इच्छया अन्यतरत्वात् उभयं वा तस्य बलवत्वे नियामकम् उल्लेख्यम्। अतएव तत्र तत्र परत्वात् नित्यत्वात् च इति भाष्ये उच्यते। तत्र बहुत्र उदाहरणेषु अस्माभिः दृष्टम्, इदं परमपि भवति नित्यमपि भवति तस्मात् परत्वात् नित्यत्वात् च इत्यादिकं। तत्र यदुक्तं तत्र परत्वं नित्यत्वं च एकस्यैव कार्यस्य तदानीम् इच्छया अन्यतरत् उभयं वा तस्य बलवत्वे नियामकं किञ्चित् वक्तव्यम् इति अस्य आशयः। वस्तुतः तत्र परत्वादिति उक्तिः एकदेशिनः। तत्र विप्रतिषेधसूत्रे कैयटे इदं प्रदर्शितम्। नौचङ्ग्युपधायारस्वः इति रस्वापेक्षया नित्यत्वात् अन्तरङ्गत्वप्रयुक्तद्वित्वस्य प्रथमतः प्रवृत्तौ अनित्यत्वादित्येव भाष्ये उक्तम्। एवं नित्यान्तरङ्गयोः बलवत्वमपि यौगपद्यासम्भवः एव इति बोध्यम् इति परिभाषेन्दुशेखरे ग्रन्थकारेण लिखितम्। अधुना सम्पूर्णस्य पाठस्य संग्रहरूपेण उपस्थापनं क्रियते भवतां स्मरणाय दृढीकरणाय च। एतावता पाठेऽस्मिन् नित्यानित्यप्रतिपादिकाः सप्तपरिभाषाः व्याख्याताः, तासां संग्रहेण पुनरेकवारं प्रस्तावं क्रियते। परान्नित्यं बलवदिति परिभाषायां कृताकृतप्रसंगी नित्यं तद्विपरीतम् अनित्यमिति निरूपितमासीत्। कृते अकृते च यच्छास्त्रं प्रवर्तते तन्नित्यमिति तदर्थः। तत्र प्रथमांशः भवति नित्यत्वांशः, द्वितीयांशः अनित्यत्वांशश्च। तयोः नित्यत्वांश विषयक निरूपणं सोदाहरणं तस्यां परिभाषायां विहितं। पाठेऽस्मिंस्तु अनित्यत्वांशमधिकृत्य सप्तपरिभाषाः व्याख्याताः। एतासु सर्वास्वपि केन हेतुना अनित्यता भवति इति स्पष्टं निरूपितम्। एताः सप्तपरिभाषाः सोदाहरणं याः व्याख्याताः ताः इत्थं सन्ति। शब्दान्तरस्य प्राप्नुवन् विधिः अनित्यो भवति। तत्र प्रमाणत्वेन शदेः शितः इति सूत्रभाष्यम् उपन्यस्तं। ततः शब्दान्तरस्य प्राप्नुवतः शब्दान्तरे प्राप्नुवतश्च अनित्यत्वं, लक्षणान्तरेण प्राप्नुवन् विधिः अनित्यः। तत्र असिद्धवदत्राभात् इति सूत्रे भाष्ये परिभाषा विषये कैयटमतम् उद्धृतं। ततः क्वचित् कृताकृत प्रसंगमात्रेणापि नित्यता यस्य च लक्षणान्तरेण निमित्तं विहन्यते न तद् अनित्यं, यस्य च लक्षणान्तरेण निमित्तं विहन्यते तदप्यनित्यं। स्वरभिन्नस्य प्राप्नुवन् विधिः अनित्यो भवति। इयञ्च लुटः प्रथमस्य डारौ रसः इति सूत्रे भाष्ये पठिता। अतः तत्रत्यं भाष्यं संक्षेपेण प्रस्तुतम्। अनया रीत्या अयं पाठः समाप्तिमगात्। शुभं भवतु।